बड़े शास्त्र ज्ञानी आपको ऐसे दिव्य चमत्कारी स्तोत्र जल्दी पता नहीं चलने देंगे। कार्य सिद्धि के लिए व्यक्ति क्या क्या नहीं करते और क्या नहीं सुनते। जो भक्ति फलित सौभाग्य एवं मनोकामना सिद्धि स्तोत्र है, केवल वही मनुष्य छोड़ देते हैं। ऐसा ही एक चमत्कारी स्तोत्र ब्राह्मण पत्नी द्वारा श्री कृष्ण को समर्पित किया गया था। अंत तक मन में श्री कृष्ण की छवि स्थापित कर अवश्य सुने यह स्तोत्र। जय श्री राधा कृष्ण। विप्रपत्नी कृत श्री कृष्ण स्तोत्र श्री ब्रह्म वैवर्त पुराण के 18वें अध्याय में एक ब्राह्मण की पत्नी द्वारा रचित श्री कृष्ण स्तोत्र है, जो कि श्री कृष्ण के जन्म पर आधारित है। इस स्तोत्र के नित्य पाठ से व्यक्ति परम उद्देश्य में सफल होकर श्री कृष्ण की तीव्र भक्ति प्राप्त करता है। भक्ति की प्राप्ति से ही व्यक्ति असंभव लक्ष्यों को साध सकता है। इस दिव्य स्तोत्र के आवर्तन अंत तक अवश्य सुने। एक स्त्री को इस स्तोत्र का पाठ नित्य करना ही चाहिए। ऐसे ही गुप्त और रहस्यमय स्तोत्र स्तुतियाँ हम आपके लिए लेकर आते रहते हैं, इसीलिए इस चैनल को सब्सक्राइब अवश्य कीजिएगा। वीडियो को अंत तक अवश्य देखिए और वीडियो के अंत में जय श्री कृष्ण कमेंट करना न भूले। आइए सुनते हैं विप्रपत्नी कृतम श्री कृष्ण स्तोत्रम। विप्रपत्नी कृतम श्री कृष्ण स्तोत्रम। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परं सृष्टिस्थित्यन्तविषये ये च देवास्त्रयः स्मृताः ते त्वदंशः सर्वबीजा ब्रह्म विष्णु महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविष्णुस्त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादिसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीहः स्वयं ज्योतिः सर्वानन्दः सनातनः अहोऽप्याकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासीनेन्द्रियी भवान् सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति केवा शक्ता विपश्चितः वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वरः प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु इति पेतुश्चिता विप्र पत्न्यस्तच्चरणाम्बुजे अभयं प्रददौ ताभ्यः प्रसन्नवदने क्षणः विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् स गतिं विप्रपत्नीनां लभते नात्र संशयः। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परं सृष्टिस्थित्यन्तविषये ये च देवास्त्रयः स्मृताः ते त्वदंशः सर्वबीजा ब्रह्म विष्णु महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविष्णुस्त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादिसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीहः स्वयं ज्योतिः सर्वानन्दः सनातनः
अहोऽप्याकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासेनेन्द्रियी भवान् सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति केवा शक्ता विपश्चितः वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वरः प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु इति पेतुश्चिता विप्र पत्न्यस्तच्चरणाम्बुजे अभयं प्रददौ ताभ्यः प्रसन्नवदने क्षणः विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् स गतिं विप्रपत्नीनां लभते नात्र संशयः त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वञ्च कारणञ्च तयोः परं सृष्टिस्थित्यन्तविषये ये च देवास्त्रयः स्मृताः ते त्वदंशः सर्वबीजा ब्रह्म विष्णो महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविराण्महाविष्णोस्त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादिसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीहः स्वयं ज्योतिः सर्वानन्दः सनातनः अहोऽप्याकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासेनेन्द्रियी भवान् सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति केवा शक्ता विपश्चितः वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वरः प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु इति पेतुश्चिता विप्र पत्न्यस्तच्चरणाम्बुजे अभयं प्रददौ ताभ्यः प्रसन्नवदने क्षणः विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् स गतिं विप्रपत्नीनां लभते नात्र संशयः त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वञ्च कारणञ्च तयोः परं सृष्टिस्थित्यन्तविषये ये च देवास्त्रयः स्मृताः ते त्वदंशः सर्वबीजा ब्रह्म विष्णो महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविराण्महाविष्णोस्त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादिसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीहः स्वयं ज्योतिः सर्वानन्दः सनातनः
अहोऽप्याकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासेनेन्द्रियी भवान् सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति केवा शक्ता विपश्चितः वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वरः प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु इति पेतुश्चिता विप्र पत्न्यस्तच्चरणाम्बुजे अभयं प्रददौ ताभ्यः प्रसन्नवदने क्षणः विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् स गतिं विप्रपत्नीनां लभते नात्र संशयः त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वञ्च कारणञ्च तयोः परं सृष्टिस्थित्यन्तविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजा ब्रह्म विष्णो महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविराण्महाविष्णोस्त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादिसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीहः स्वयं ज्योतिः सर्वानन्दः सनातनः अहोऽप्याकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासेनेन्द्रियी भवान् सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति केवा शक्ता विपश्चितः वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वरः प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु इति पेतुश्चिता विप्र पत्न्यस्तच्चरणाम्बुजे अभयं प्रददौ ताभ्यः प्रसन्नवदने क्षणः विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् स गतिं विप्रपत्नीनां लभते नात्र संशयः। ओम इति श्रीब्रह्मवैवर्तते पुराणे श्रीकृष्णजन्मखण्डे अष्टादशोऽध्याये विप्रपत्नीकृत श्रीकृष्णस्तोत्रं सम्पूर्णम्।